ॐ श्रोत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहृदिवन्तौष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते यङ्लुक् प्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र सप्तमः पाठः गतपाठः प्रवृत्तः। अस्मिन् सप्तमे पाठे तत्र सर्वादौ तावत् हाक् हाङ् अर्थात् ओहाक् ओहाङ् इति धातोः समानानि एव रूपाणि भवन्ति इति कृत्वा सर्वाणि रूपाणि तत्र यः विशेषः आसीत् सः विशेषः पठितः। मूले प्रदत्तानि रूपाणि च पुरस्कृत्य अस्माभिः अत्र रूपाणि दृष्टानि। तत्र उक्तम् ईहल्यगोः जाहीतः इह जहातेश्च आचहौ लोपो यि उमास्था एर्लि इत्येते पञ्चापि न भवन्ति। स्थिपानिर्देशात् जाहति जाहासि जाहेषि जाहीथः जाहीथा जाहीहि अजाहेत् अजाहात् अजाहीताम् अजाहुः जाहीयात् आशिषि जाहायात् अजाहासीत् अजाहासिष्टाम् अजाहासिष्यत् अजाहिष्यत्। ततः लुकालुप्ते प्रत्ययलक्षणाभावात् स्वपिस्यमीति उत्पन्न ऋताद्भेति गणनिर्दिष्टत्वात् इणन सा स्वपीति सा स्वप्ति सा स्वप्तः सा स्वपति नाम ञिष्वपिति धातोः रूपाणि अग्रे अस्माभिः पठितानि। तत्र सर्वेषु लकारेषु पठितानि। आशिषि वचिस्वपि यजाजनाङ्किति इत्यनेन उत्तमं नाम सम्प्रसारणं भवति इत्यपि पठितं। ततः ऋदुपदाः वर्तन्ते ये धातवः ऋकारान्ताश्च वर्तन्ते ये धातवः तेभ्यः धातुभ्यः तेषां धातूनां तत्र ऋक् ऋक् रीक् इत्येते आगमाः भवन्ति इति पठितं। तत्र सूत्रक्रमानुरोधेन आदौ तावत् इदं नाम ऋदुपदः धातुः वृत् इति अस्माभिः दृष्टः गृहीतः। अत्र अस्य धातोः ऋगागमे सति रीगागमे सति अपि च ऋगागमे सति ऋकागमे सति अपि च रीक् आगमे सति नाम ऋक् ऋक् रीक् आगमे सति अस्माभिः रूपाणि दृष्टानि दृश्यमानानि च वर्तन्ते। तत्र गतपाठे तावत् लटः आरभ्य तत्र एवं लङ् यावत् लङ् लकारं यावत् अस्माभिः तत्र रूपाणि दृष्टानि वर्तन्ते। समीचीनं। तत्र वर्वृतीति वरिवृतीति वरिवृतीति इत्यादीनि रूपाणि दृष्टानि। लङ् लकारं यावदेव इति वा अथवा तत्र नैव लङ् लकारं यावदेव इति न विधिलिङ्गः रूपाणि अपि दृष्टानि। वर्वृत्यात् वरिवृत्यात् इत्यादीनि आशीर्लिङ्गः अपि दृष्टानि वर्वृत्यात् वरिवृत्यात् इत्यादीनि पुनश्च लुङः रूपाणि अधुना द्रष्टव्यानि अस्माभिः वर्तन्ते। लुङि कश्चन विशेषः यः उक्तः सोऽपि ईषद् व्याख्यायाम् अस्माभिः दृष्टः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः तत्र इत्थमासन्।
अवर्वा इति लङः सिपि अवर्वर्त् स् इति स्थिते जष्ट्वे दश्च इति दकारस्य रुत्वे रोरि इति पूर्वरेफस्य लोपे ढ्रलोपे पूर्वस्य दीर्घोणः इति दीर्घे हल्ङ्यादिना सिपो लोपे रेफस्य विसर्गे इति भावः। अङ्नेति पुषाद्युतादि इत्यनेन इति शेषः अस्ति सिजोपरिक्ते इति नित्यम् ईट् इति तत्र उक्तम्। ततः तत्र अग्रे वस्तुतः व्याख्यात्र तु डुक्रियकरणे नाम क्रिय इति नाम ऋकारान्तस्य धातोः विषये विवरणम् आरब्धं वर्तते, परन्तु अस्माभिस्तु वृत् इति ऋदुपदस्य धातोः सर्वाणि रूपाणि वक्तव्यानि सन्ति। तत्र मूले पश्यामश्चेत् अवर्वर्तीत् इति ऋकः पक्षे, अवरिवर्तीत् इति ऋकः पक्षे, अवरीवर्तीत् इति च रीकः पक्षे रूपाणि उक्तानि सन्ति। अस्माभिः क्रमशः वक्तव्यानि सन्ति। एतावान् विशेषः गते पाठे अस्माकं क्रमे प्रवृत्तः। अयं सप्तमः पाठः अस्मत्क्रमे सम्पन्नः। अधुना तावत् अस्माकं क्रमे तिङन्ते यङ्लुक् प्रकरणस्य अस्य अष्टमः पाठः आरब्धो भवति। अत्र लुङि वयम् आदौ ऋकः पक्षे रूपाणि वदामः, ततः ऋकः पक्षे वदिष्यामः, ततः रीकः पक्षे वदिष्यामः। सम्यक्। तत्र प्रथमपुरुषस्य एकवचने अवर्वर्तीत्, द्विवचने अवर्वर्तिष्ठाम् अवर्वर्तिषु इति बहुवचने, मध्यमपुरुषे अवर्वर्तीः अवर्वर्तिष्ठम् अवर्वर्तिष्ठ अवर्वर्तिषम् अवर्वर्तिष्व अवर्वर्तिष्म। समीचीनम्। ऋकः पक्षे अधुना वदामः अवरिवर्तीत् अवरिवर्तिष्ठाम् अवरिवर्तिषुः अवरिवर्तीः अवरिवर्तिष्ठ अवरिवर्तिष्ठं द्विवचने, बहुवचने अवरिवर्तिष्ठ उत्तमपुरुषे अवरिवर्तिषि अवरिवर्तिष्वहि नैव अवरिवर्तिषम् अवरिवर्तिष्व अवरिवर्तिष्म, एवं खलु। ततः रीकः पक्षे अवरीवर्तीत् अवरीवर्तिष्ठाम् अवरीवर्तिषुः अवरीवर्तीः अवरीवर्तिष्ठम् अवरीवर्तिष्ठ अवरीवर्तिषम् अवरीवर्तिष्व अवरीवर्तिष्म इति इमानि रूपाणि तत्र भवन्ति। समीचीनम्। लृङ्लकारे अपि रूपाणि वदामः, तत्रापि आदौ ऋकः पक्षे वदिष्यामः, तदनन्तरं ऋकः पक्षे, तदनन्तरं रीकः पक्षे। तत्र ऋकः पक्षे आदौ वदामः अवर्वर्तिष्यत् अवर्वर्तिष्यताम् अवर्वर्तिष्यन् अवर्वर्तिष्यः अवर्वर्तिष्यतम् अवर्वर्तिष्यत अवर्वर्तिष्यम् अवर्वर्तिष्याव अवर्वर्तिष्याम। ऋकः पक्षे अवरिवर्तिष्यत् अवरिवर्तिष्यताम् अवरिवर्तिष्यन् अवरिवर्तिष्यः अवरिवर्तिष्यतम् अवरिवर्तिष्यत अवरिवर्तिष्यम् अवरिवर्तिष्याव अवरिवर्तिष्याम। रीकः पक्षे अवरीवर्तिष्यत् अवरीवर्तिष्यताम् अवरीवर्तिष्यन् अवरीवर्तिष्यः अवरीवर्तिष्यतम् अवरीवर्तिष्यत अवरीवर्तिष्यम् अवरीवर्तिष्याव अवरीवर्तिष्याम इति इमानि अत्र रूपाणि भवन्ति। समीचीनं। ततः इदानीं ऋदुपदस्य धातोः विषये अग्रे उच्यमानं वर्तते। किं कथयति पश्यन्तु। व्याख्याता कथयति अथ डुक्रियकरणे इति धातोरुदाहरति चर्करीति, मूलपश्यन्तु चर्करीति केन ऋतश्च इत्यनेन ऋक् ऋक् रीक् एते आगमाः भविष्यन्ति। चर्करीति चर्कर्ति चरिकर्ति, एवं खलु। ततः चरीकर्ति
चर्कृतः चर्क्रति नाम इमानि रूपाणि तत्र चर्कृतः चर्क्रति इति मध्यमपुरुषस्य द्विवचनस्य रूपाणि सन्ति। प्रथमपुरुषे अत्रापि तत्र रूपभेदः भविष्यति। सम्यक्। तत्र ऋगागमपक्षे ऋगागमपक्षे चर्करीति इत्यस्ति। ऋगागमपक्षे ईटः पक्षे च समीचीनं यं वा इत्यपि अस्ति। ऋगागमपक्षे एव ईडभावपक्षे चर्कर्ति एवं खलु। ततः अग्रे यद्रूपं मूले प्रदत्तं वर्तते तद् ऋगागमपक्षे वर्तते चरिकर्ति। अत्रापि ईडागमः भवेदेव खलु। चरिकरीति इत्यपि भवेत्। समीचीनं। रीकः पक्षे अपि चरीकर्ति इति तु ईडभावपक्षे अस्ति, परन्तु ईटपक्षे चरीकरीति इत्यपि रूपं स्यात् वा न वा इति प्रथमपुरुषस्य एकवचने एव इमानि अत्र रूपाणि भवन्ति। एवं खलु। साक्षात् तथैव यथा पूर्वं रूपाणि अस्माभिः साधितानि। ततः द्विवचने चरकृतः चर्क्रति, परन्तु एतत् ऋकः पक्षे अस्ति। ऋकः पक्षे चरीकृतः चरीकृति बहुवचने, ऋकः पक्षे चरीकृतः चरीकृति एवं रूपाणि भविष्यन्ति। समीचीनम्। इति प्रथमपुरुषे रूपाणि केवलानि। मध्यमपुरुषे चरकरीषि नाम ऋकः पक्षे चरकरीषि चर्कर्षि नाम ऋकः ईटः च पक्षे चर्करीषि, केवले नाम ईडभावपक्षे ऋकः च पक्षे चर्कर्षि। एवं ऋकः पक्षे चरिकरीषि, ईटः पक्षे ईडभावपक्षे चरिकर्षि। रीकः पक्षे ईटि च चरिकरीषि, ऋकः ईडभावपक्षे चरीकर्षि एवं खलु। इति मध्यमपुरुषस्य एकवचने एव इमानि रूपाणि षड्रूपाणि। द्विवचने ऋकः पक्षे चर्कृतः, ऋकः पक्षे चरीकृतः, ऋकः पक्षे चरीकृतः। सम्यक्। बहुवचने ऋकः पक्षे चर्कृतः, ऋकः पक्षे चरीकृतः, ऋकः पक्षे चरीकृतः एवं रीत्या। सम्यक्। तथा उत्तमपुरुषे ईटि ऋकि च चर्करीमि चर्कर्मि। ततः ईटि ऋकि च चरिकरीमि चरिकर्मि। ईडभावपक्षे अपि उच्यमानमस्ति। ऋकः पक्षे चरीकरीमि, ईडभावपक्षे चरीकर्मि। सम्यक्। ततः द्विवचने ऋकः पक्षे चर्कृवः, ततः ऋकः पक्षे चरीकृवः, ऋकः पक्षे चरीकृवः। उत्तमपुरुषस्य बहुवचने ऋकः पक्षे चर्कृमः, ऋकः पक्षे चरीकृमः, ऋकः पक्षे चरीकृमः। सम्यक्। एवं रूपाणि भवन्ति। ततः लिटि वदामः। व्याख्याता तु साक्षात् तत्र विधिलिङ्गी एव चर्चां कुर्वन् अस्ति। मूले तावत् तत्र लिटः रूपम् एकं दत्तमस्ति
चरकरान् चकार तत्रापि रुकि एवं खलु। तर्हि रुकि एव वदामः आदौ। चरकरान् चकार चरकरान् चक्रतुः चरकरान् चक्रुः चरकरान् चकर्थ चरकरान् चक्रतुः चरकरान् चक्र चरकरान् चकार चरकरान् चक्र चरकरान् चक्रिव चरकरान् चक्रिम। सम्यक्। इदानीं रुकि रिकि रीकि च आदौ क्रियः अनुप्रयोगे एव सर्वाणि वदामः। ततः रुकि रिकि रीकि भुवः अनुप्रयोगे वदिष्यामः। ततः रुकि रिकि रीकि च असः अनुप्रयोगे अपि वदिष्यामः। एवं रीत्या क्रमशः गच्छामः। समीचीनं। तर्हि तत्र ऋकः पक्षे आदौ वदामः। रुकः पक्षे उक्तानि खलु, ऋकः पक्षे वदामः। चरिकरान् चकार चरिकरान् चक्रतुः चरिकरान् चक्रुः चरिकरान् चकर्थ चरिकरान् चक्रतुः चरिकरान् चक्र चरिकरान् चकार चरिकरान् चक्रिव चरिकरान् उत्तमपुरुषद्विवचने रूपद्वयम् अननुत्तमो वा। चरिकरान् चकार चरिकरान् चकर चरिकरान् चक्रिव चरिकरान् चक्रिम। सम्यक्। ततः भूलिटि रीकः पक्षे अपि वक्तव्यानि खलु। चरीकरान् चकार चरीकरान् चक्रतुः चरीकरान् चक्रुः चरीकरान् चकर्थ चरीकरान् चक्रतुः चरीकरान् चक्र चरीकरान् चकार चरीकरान् चक्र चरीकरान् चक्रिव चरीकरान् चक्रिम। एवं खलु। ततः भुविलिटि रुकः पक्षे भुविलिटि। चरकरां बभूव चरकरां बभूवतुः चरकरां बभूवुः चरकरां बभूविथ चरकरां बभूवतुः चरकरां बभूव चरकरां बभूव चरकरां बभूविव चरकरां बभूविम। अधुना ऋकः पक्षे चरिकरां बभूव चरिकरां बभूवतुः चरिकरां बभूवुः चरिकरां बभूविथ चरिकरां बभूवतुः चरिकरां बभूव चरिकरां बभूव चरिकरां बभूविव चरिकरां बभूविम। ततः ऋकः पक्षे चरीकरां बभूव चरीकरां बभूवतुः चरीकरां बभूवुः चरीकरां बभूविथ चरीकरां बभूवतुः चरीकरां बभूव चरीकरां बभूव चरीकरां बभूविव चरीकरां बभूविम। सम्यक्। इदानीं रुकः पक्षे असि लिटि नाम असः अनुप्रयोगे। चरकरामास चरकरामासतुः चरकरामासुः चरकरामासिथ चरकरामासत्थुः चरकरामास चरकरामास चरकरामासिव चरकरामासिम। ऋकः पक्षे चरिकरामास चरिकरामासतुः चरिकरामासुः चरिकरामासिथ चरिकरामासतुः चरिकरामास चरिकरामास चरिकरामासिव चरिकरामासिम। इदानीं ऋकः पक्षे चरीकरामास चरीकरामासतुः चरीकरामासुः चरीकरामासिथ चरीकरामासतुः चरीकरामास चरीकरामास चरीकरामासिव चरीकरामासिम। इमानि रूपाणि भवन्ति। ततः अग्रे लुट् लकारः भवति। अत्र आदौ ऋकः पक्षे रूपाणि वदिष्यामः। मूले चर्करिता इति एकमेव रूपं दत्तमस्ति, अन्यानि सर्वाणि वदामः। ऋकः पक्षे चर्करिता चर्करितारौ चर्करितारः चर्करितासि चर्करितास्थः चर्करितास्थ चर्करितास्मि चर्करितास्वः चर्करितास्मः। ततः ऋकः पक्षे चरिकरिता चरिकरितारौ चरिकरितारः चरिकरितासि चरिकरितास्थः चरिकरितास्थ चरिकरितास्मि चरिकरितास्वः चरिकरितास्मः। ऋकः पक्षे चरीकरिता चरीकरितारौ चरीकरितारः चरीकरितासि चरीकरितास्थः चरीकरितास्थ चरीकरितास्मि चरीकरितास्वः चरीकरितास्मः। एवं खलु। ततः लृटः रूपाणि वदामः। तत्रापि आदौ ऋकः पक्षे चर्गरिष्यति चर्गरिष्यतः चर्गरिष्यन्ति चर्गरिष्यसि चर्गरिष्यत्थः चर्गरिष्यथः चर्गरिष्यामि चर्गरिष्यावः चर्गरिष्यामः। ऋकः पक्षे चरिकरिष्यति चरिकरिष्यतः चरिकरिष्यन्ति चरिकरिष्यसि चरिकरिष्यत्थः चरिकरिष्यथः चरिकरिष्यामि चरिकरिष्यावः चरिकरिष्यामः। ऋकः पक्षे चरीकरिष्यति चरीकरिष्यतः चरीकरिष्यन्ति चरीकरिष्यसि चरीकरिष्यत्थः चरीकरिष्यथः चरीकरिष्यामि चरीकरिष्यावः चरीकरिष्यामः। सम्यक्। तत्र लोटि ऋकः पक्षे आदौ वदामः। चर्करीतु
ईडागमोऽपि भविष्यति खलु। ईडागमविकल्पः चर्कर्तु। सम्यक्। द्विवचने चरकृतां, बहुवचने चरक्रतु। सम्यक्। ततः मध्यमपुरुषे चरकृहि द्विवचने, चरकृतं बहुवचने चरकृता। इदानीं ऋकः पक्षे वदामः। ईटः पक्षे ऋकि ईटि च चरिकरीतु पक्षे, ईडभावपक्षे चरिकर्तु। समीचीनं। द्विवचने चरिकृतां, बहुवचने तत्र चरिक्रतु इति प्रथमपुरुषः। मध्यमपुरुषे चरिकृहि, चरिकृतात् इत्यपि भविष्यति खलु पक्षे। तातङ्गं पूर्वमपि चरकृतात् इति तातङ्गपक्षे रूपाणि अवगन्तव्यानि। सम्यक्। कथम्? एवं चरिकृहि चरिकृतात् द्विवचने, चरिकृतं बहुवचने तत्र चरिकृता इति मध्यमपुरुषः। उत्तमपुरुषे तत्र उत्तमपुरुषे ऋकः पक्षेन उक्तं खलु मया, तत्र चर्कराणि इति। ऋकः पक्षे चरिकराणि। सम्यक्। द्विवचने चरिकराव, बहुवचने चरिकराम इति ऋकः पक्षे। अधुना रीकः पक्षे वदिष्यामः। तत्र रीकि ईटि च चरीकरीतु पक्षे चरीकर्तु। द्विवचने चरीकृतां, बहुवचने चरीक्रतु इति प्रथमपुरुषः रीकः पक्षे। मध्यमपुरुषे तत्र चरीकृहि चरीकृतात् द्विवचने चरीकृतं, बहुवचने चरीकृत। उत्तमपुरुषे एकवचने चरीकराणि, द्विवचने चरीकराव, बहुवचने चरीकराम। एवम् अत्र रूपाणि ज्ञातव्यानि। सम्यक्। लङि कथयति पश्यन्तु। अचर्करीत् अचर्कः इति रूपद्वयं कथयति। व्याख्याता तत्र कथयति, व्याख्याता किमपि नोक्तं, व्याख्याता तु अग्रे गच्छन्नस्ति तावदेव। नाम ईटः पक्षे तत्र अचर्करीत् इति रूपं भवति। तत्र ईट् यस्मिन् पक्षे न भवति तत्र तकारः यः वर्तते, अचर्कर्त् इति स्थितिः जायते खलु, तस्य हलयानेन लोपः भवति, अचर्कः इति भवति। सम्यक्। अतः प्रकृते ऋकः पक्षे रूपद्वयम् अचर्करीत् अचर्कः। सम्यक्। द्विवचने अचर्कृतां, बहुवचने अचर्क्रत्। सम्यक्। ततः मध्यमपुरुषस्य एकवचने ऋकः पक्षे रूपद्वयम् ईटः विकल्पद्वारा अचर्करीः अचर्कः। द्विवचने अचर्कृतं, बहुवचने अचर्कृत। उत्तमपुरुषे अचर्करम् अचर्कृव अचर्कृम। इमानि रूपाणि ऋकः पक्षे। अधुना ऋकः पक्षे वदिष्यामः। ऋकः पक्षे ऋकः पक्षे एकवचने अचरिकरीत्, नैव तत्र ऋकः पक्षे एवं सत्यम् अचरिकरीत् अचरिकरी ऋकः ईटः च पक्षे अचरिकरीत् पक्षे ईडभावपक्षे अचरिकः। एवं खलु, यतोहि तस्य तकारस्य हलयानेन लोपः भविष्यति। एवं खलु।
द्विवचने अचरिकृतां, बहुवचने अचरिकृत्, मध्यमपुरुषस्य एकवचने अचरिकरीः अचरिकः। सम्यक्। द्विवचने अर्थात् थसि अचरिकृतं, बहुवचने अचरिकृता, उत्तमपुरुषस्य एकवचने करं, द्विवचने अचरिकृव, बहुवचने अचरिकृम। सम्यक्। इति लटि रिकः पक्षे, अधुना रीकः पक्षे तत्र प्रथमपुरुषस्य एकवचने अचरीकरीत्, ईटः पक्षे, ईडभावपक्षे अचरीकः। समीचीनं। हलङ्यादिलोपः अत्र व्यवस्थापनीयः, स्मर्तव्यः। द्विवचने अचरीकृतां, बहुवचने अचरीकृत्, मध्यमपुरुषस्य एकवचने अचरीकरीः अचरीकः, द्विवचने अचरीकृतं, बहुवचने अचरीकृता, उत्तमपुरुषस्य एकवचने अचरीकरं, द्विवचने अचरीकृव, बहुवचने अचरीकृम इति लङ्लकारः अत्र भवति। समीचीनम्। अग्रे विधिलिङ्लकारः अस्ति, तत्र चरक्रयात् इति कथयति, व्याख्याता कथयति चरक्रयात् विधिलिङ्गस्तिङः सार्वधातुकत्वात् अकृतसार्वधातुकयोर्दीर्घः इति दीर्घो न, एवं खलु। अतः चरक्रयात् एवं तत्र चरक्रियात् चरक्रियातां चरक्रियुः, चरक्रियाः चरक्रियातं चरक्रियात चरक्रियां चरक्रियाव चरक्रियाम। सम्यक्। इति रुकः पक्षे, रिकः पक्षे तत्र रूपाणि चरिक्रियात् चरिक्रियातां चरिक्रियुः, चरिक्रियाः चरिक्रियातं चरिक्रियात चरिक्रियां चरिक्रियाव चरिक्रियाम। समीचीनम्। ततः अग्रे रीकः पक्षे वदामः। चरीक्रियात् चरीक्रियातां चरीक्रियुः, चरीक्रियाः चरीक्रियातं चरीक्रियात चरीक्रियां चरीक्रियाव चरीक्रियाम। इमानि रूपाणि भवन्ति। समीचीनम्। अग्रे आशीर्लिङ्गः अस्ति, व्याख्याता कथयति आशिषि रिङ् चर्क्रियात्, मूले कथयति आशीर्लिङ्गः आर्धातुकत्वात् रिङ् शैक्लिङ्षु इति रिङ्भावः इति भवति इति भावः। सम्यक्। अतः चर्क्रियात् चर्क्रियास्थान् चर्क्रियासुः, चर्क्रियाः चर्क्रियास्थं चर्क्रियास्त चर्क्रियासं चर्क्रियास्व चर्क्रियास्म। सम्यक्। ततः रिकः पक्षे चरिक्रियात् चरिक्रियास्थान् चरिक्रियासुः, चरिक्रियाः चरिक्रियास्तं चरिक्रियास्त चरिक्रियासं चरिक्रियास्व चरिक्रियास्म। रीकः पक्षे चरीक्रियात् चरीक्रियास्तां चरीक्रियासुः, चरीक्रियाः चरीक्रियास्तं चरीक्रियास्त चरीक्रियासं चरीक्रियास्व चरीक्रियास्म। इमानि रूपाणि भवन्ति। लुङि कथयति अचर्कारीत्, व्याख्याता कथयति लुङि अचर्कारीदिति सिचिवृद्धिः इति। अतः रुकः पक्षे आदौ वदामः। अचर्कारीत् अचर्कारिष्टाम् अचर्कारिषुः अचर्कारीः अचर्कारिष्टम् अचर्कारिष्ट अचर्कारिषम् अचर्कारिष्व अचर्कारिष्म। समीचीनम्। रिकः पक्षे तत्र अचरिकारीत् अचरिकारिष्टाम् अचरिकारिषुः अचरिकारीः अचरिकारिष्टम् अचरिकारिष्ट अचरिकारिषम् अचरिकारिष्व अचरिकारिष्म। सम्यक्। ततः रीकः पक्षे अचरीकारीत् अचरीकारिष्टाम् अचरीकारिषुः अचरीकारीः अचरीकारिष्टम् अचरीकारिष्ट अचरीकारिषम् अचरीकारिष्व अचरीकारिष्म। इमानि रूपाणि भवन्ति। ततः अग्रे लृङ्लकारः भवति, तस्यापि रूपाणि वदामः। आदौ रुकः पक्षे
अचर्करिष्यत् अचर्करिष्यताम् अचर्करिष्यन् अचर्करिष्यः अचर्करिष्यतम् अचर्करिष्यन् अचर्करिष्यत अचर्करिष्यम् अचर्करिष्याव अचर्करिष्याम। रिकः पक्षे अचरिकरिष्यत् अचरिकरिष्यताम् अचरिकरिष्यन् अचरिकरिष्यतः अचरिकरिष्यः अचरिकरिष्यतम् अचरिकरिष्यत अचरिकरिष्यम् अचरिकरिष्याव अचरिकरिष्याम। रीकः पक्षे अचरीकरिष्यत् अचरीकरिष्यत् ताम् अचरीकरिष्यन् अचरीकरिष्यः अचरीकरिष्यतम् अचरीकरिष्यत अचरीकरिष्यम् अचरीकरिष्याव अचरीकरिष्याम। इमानि रूपाणि भवन्ति। समीचीनम्। इदानीमग्रे कश्चन विशेषः उच्यमानः अस्ति। कथयति व्याख्याता इङ्गितं करोति ऋतश्च इति तपरत्वान्नेहेति। मूले पश्यन्तु ऋतश्च इति तपरत्वान्नेः तपरत्वान्नेह नाम अत्र नाम क्व कृ इति धातुः पूर्वं विक्षेपार्थकः पठितः खलु। कृ विक्षेपे अत्र तु ह्रस्वः ऋवर्णः नास्ति, अत्र तु दीर्घः अस्ति। अतः नेह नाम अत्र न भवति। किं न भवति? ऋग् ऋक् रीक् वा अत्र न भवन्ति इति भावः। समीचीनम्। अतः कथयति चाकर्ति इति भवति। कथयति ईडभावे रूपं कथं प्रक्रिया? कृ इति भवति खलु, ततः धातोः द्वित्वं कृ नाम यङ्लुकि सति, उरदत्वं कर्कृ हलादिशेषः नाम उरदत्वं रपर्सन् ककृ अभ्यासे चर्च चकृ न कुहोश्चु इति चुक्तं खलु। चकृ इत्यवस्थायां दीर्घोकितः इत्यनेन दीर्घः भवति चाकृ इति जायते। चाकृ इति यङ्लुङन्तात् धातोः तिपि ईटि च शपागच्छति तस्य तु सर्वत्र यथा पूर्वं लुक् भवत्येव। चाकृ ईति। समीचीनम्। ततः मूले रूपं प्रदत्तं वर्तते चाकर्त्याम् ईडभावपक्षरूपं दत्तमस्ति। ईटः पक्षे तु तदेव चाकृ ईति इत्यवस्थायां धातोः गुणः चाकर् ईति चाकरीति इति रूपम्। एवं खलु। चाकरीति पक्षे यत्र ईट् न भवति तत्र चाकर्ति चाकर्ति नाम चाकर्ति चाकर्ति इति भवति इति भावः। अग्रे कथयति न च अभ्यासह्रस्वे रीगृत्वतः इति रीक्षङ्क्यः। एवं खलु। नित्यत्वात् उरदत्वस्य प्राप्तेः नाम कृताकृतप्रसङ्गी अस्ति कः? किम्? उत्वम् उरदत्वम् उरुत् इति। अतः रीगृत्वतः इति रीक् न भवति इति उच्यते। अग्रे कथयति चाकीर्तः चाकिरति। एवं खलु। चाकीर्तः इति द्विवचने, चाकिरति इति बहुवचने, इत्यादि नाम इत्यादीनि रूपाणि भवन्ति इति भावः। कथयति ङित्वाद् गुणाभावे ऋतः इत्थं रपरत्वं क्व चाकीर्तः चाकिरति इत्यादिषु। ईटि कथयति न चाकरीति चाकीर्तः चाकिर्रति इत्यादीनि रूपाणि भवन्ति। मध्यमपुरुषे चाकरीषि चाकर्षि नाम ईडविकल्पद्वारा, द्विवचने चाकीर्थः बहुवचने चाकीर्था, उत्तमपुरुषे चाकरीमि चाकर्मि द्विवचने चाकीर्वः बहुवचने चाकीर्मः। सम्यक्। ततः लिटि चाकराञ्चकार इति एकं रूपं दत्तमस्ति, अन्यानि रूपाणि वयं कथयामः। तत्र चाकराञ्चकार चाकराञ्चक्रतुः चाकराञ्चक्रुः चाकराञ्चकर्थ चाकराञ्चक्रतुः चाकराञ्चक्र
चाकराञ्चकार चाकराञ्चकर चाकराञ्चकृव चाकराञ्चकृम बहुलिटि चाकरां बभूव चाकरां बभूवतुः चाकरां बभूवुः चाकरां बभूविथ चाकरां बभूवथुः चाकरां बभूव चाकरां बभूव चाकरां बभूविव चाकरां बभूविम असिलिटि चाकरामास चाकरामासतुः चाकरामासुः चाकरामासिथ चाकरामासत्थुः चाकरामास चाकरामास चाकरामासिव चाकरामासिम लुटि चाकरिता मूले न व्याख्यायां दत्तमस्ति एकं रूपं चाकरिता मूले किमस्ति अग्रे चाकरिति इत्येव दत्तं तावदेव अग्रे तृपलवनसन्तरणयोः इति धातोः विषये विशेषः वक्ष्यते अस्तु सर्वाणि रूपाणि वदामः चाकरिता चाकरितारौ चाकरितारः चाकरितासि चाकरितास्थः चाकरितास्थ चाकरितास्मि चाकरितास्वः चाकरितास्मः ततः अग्रे लृट् भवति तद् व्याख्यात्रा न दत्तं वयं वदामः चाकरिष्यति चाकरिष्यतः चाकरिष्यन्ति चाकरिष्यसि चाकरिष्यत्थः चाकरिष्यथः चाकरिष्यामि चाकरिष्यावः चाकरिष्यामः लोटि कथयति चाकर्तु चाकर्तात् चाकिरतु परन्तु ईटः पक्षे अपि रूपं भविष्यति खलु चाकरीतु चाकर्तु इति वक्तव्यं चाकीर्तात् तातङः पक्षे तु दत्तमेव अस्ति द्विवचने अपि भवति खलु चाकीर्तां बहुवचने चाकीरतु मध्यमपुरुषस्य एकवचनस्य रूपं कथयति चाकीर्हि पक्षे चाकीर्तात् तातङः पक्षे द्विवचने चाकीर्तं बहुवचने चाकीर्त उत्तमपुरुषे चाकराणि चाकराव चाकराम चाकराणि इति एकं रूपं मूले प्रदत्तमस्ति लङः रूपं कथयति अचाकरीत् अचाकः इति रूपद्वयं भविष्यति नाम पक्षे ईटः अभावपक्षे हल्ङ्यादिना लोपे सति अचाकः इत्यपि भवति द्विवचने कथयति अचाकीर्तां बहुवचने कथयति अचाकरुः सम्यक् मध्यमपुरुषे अचाकरीः अचाकः रूपद्वयं द्विवचने अचाकीर्तं बहुवचने अचाकीर्ता उत्तमपुरुषे अचाकरम् अचाकीर्व अचाकीर्म इति इमानि रूपाणि भवन्ति सम्यक् ततः कथयति विधावाशिषि च नाम विधिलिङ्गे आशिषि च चाकीर्यात् कथयति नाम प्रथमपुरुषस्य एकवचने रूपं समानमिति भावः कथयति यासुटो मित्वान् नगुणः ईकारस्य इति भावः इत्त्वं हलिचति दीर्घः चाकीर्यातां चाकीर्यास्ताम् इत्यादि आदौ विधिलिङ्गे वदामः चाकीर्यात् चाकीर्यातां चाकीर्युः चाकीर्याः चाकीर्यातं चाकीर्यात् चाकीर्यात चाकीर्यान् चाकीर्याव चाकीर्यामः आशीलिङ्गे चाकीर्यात् चाकीर्यास्तां चाकीर्यासुः चाकीर्याः चाकीर्यास्तं चाकीर्यास्त चाकीर्यासं चाकीर्यास्व चाकीर्यास्म सम्यक् ततः लुङि कथयति व्याख्याता लुङि अचाकारीत् अचाकारिष्टाम् इत्यादि अचाकारीत् अचाकारिष्टाम् अचाकारिषु अचाकारीः अचाकारिष्टम् अचाकारिष्ट अचाकारिषम् अचाकारिष्व अचाकारिष्म लृङि अचाकरिष्यत् अचाकरिष्यताम् अचाकरिष्यन् अचाकरिष्यः अचाकरिष्यतम् अचाकरिष्यत अचाकरिष्यम् अचाकरिष्याव अचाकरिष्याम इमानि रूपाणि भवन्ति अग्रे कथयति एवं तृप्लवनसन्तरणयोः इत्यस्यापि रूपाणि इति भावः तत्र मूले अस्ति खलु तातर्ति तातीर्तः तातिरति तातीर्हि तातराणि अतातरीत् अतातः अतातीर्ताम् अतातरुः अतातरीत् अतातरिष्टाम् इत्यादि नाम इमानि रूपाणि मूले दृश्यन्ते खलु अस्तु क्रमशः वदिष्यामः परन्तु प्रथमं व्याख्याता किं कथयन्नस्ति इति पश्यामः अद्वैतदीपिकायां तु चोद्यं नावतरीतर्तीति लेखकप्रमादः चोद्यन्तु नावतातर्तीति पाठः प्रामाणिकः अद्वैतदीपिकाख्ये ग्रन्थे कस्यचन प्रयोगस्य यङ्लुगन्तप्रयोगस्य विषये अत्र साधुत्वम् उच्यमानमस्ति व्याख्यात्र अस्तु रूपाणि वदामः तत्र प्रथमपुरुषस्य एकवचने तातरीति ईटः पक्षे तातर्तीति ईडभावपक्षे द्विवचने तातीर्तः सम्यक् बहुवचने तातिरति मध्यमपुरुषे
तातरीषि तातर्षि तातीर्थः तातीर्थः इति रूपाणि भवन्ति। तातरीमि तातर्मि तातीर्वः तातीर्मः इति उत्तमपुरुषे रूपाणि भवन्ति। लिटि तत्रापि कृञ् लिटि तातराञ्चकार तातराञ्चक्रतुः तातराञ्चक्रुः तातराञ्चकर्थ तातराञ्चक्रतुः तातराञ्चक्र तातराञ्चकार तातराञ्चकृव तातराञ्चकृम चक्रुव तातराञ्चकृम भूलिटि तातरां बभूव तातरां बभूवतुः तातरां बभूवुः तातरां बभूविथ तातरां बभूवत्थुः तातरां बभूव तातरां बभूव तातरां बभूविव तातरां बभूविम असिलिटि तातरामास तातरामासतुः तातरामासुः तातरामासिथ तातरामासत्थुः तातरामास तातरामास तातरामासिव तातरामासिम लुटि तातरिता तातरितारौ तातरितारः तातरितासि तातरितास्थः तातरितास्थ तातरितास्मि तातरितास्वः तातरितास्मः लृटि तातरिष्यति तातरिष्यत्तः तातरिष्यन्ति तातरिष्यसि तातरिष्यत्थः तातरिष्यथ तातरिष्यामि तातरिष्यावः तातरिष्यामः सम्यक्। ततः लोट् लकारः भवति तस्य प्रथमपुरुषे तातरीतु तातर्तु तातीर्तात् इति प्रथमपुरुषस्य एकवचने एव त्रीणि रूपाणि द्विवचने तातीर्तां बहुवचने तातिरतु तातरितु मध्यमपुरुषे तातीर्हि तातीर्तात् इति एकवचने द्विवचने तातीर्तं बहुवचने तातीर्ता ततः तातराणि तातराव तातराम इति उत्तमपुरुषे लङि अतातरीत् अतातः द्विवचने अतातीर्तां बहुवचने अतातरुः ततः तत्र नाम मध्यमपुरुषस्य एकवचने अतातरीः अतातः इति रूपद्वयं द्विवचने अतातीर्थं बहुवचने अतातीर्त उत्तमपुरुषे अतातरम् अतातीर्व अतातीर्म इमानि रूपाणि भवन्ति। लिङि नाम विधिलिङि तातीर्यात् तातीर्यातां तातीर्युः तातीर्याः तातीर्यात्तं तातीर्यात तातीर्यां तातीर्याव तातीर्याम नाम सर्वे विशेषाः पूर्वपदेव कृविक्षेपे इति पदेव। आशीर्लिङि तातीर्यात् तातीर्यास्तां तातीर्यासुः तातीर्याः तातीर्यास्तं तातीर्यास्त तातीर्यासं तातीर्यास्व तातीर्यास्म लुङि तद् सिचिविधि परस्मैपदेषु इति पुरस्कृत्य पूर्वदेव अतातारीत् अतातारिष्टाम् अतातारिषुः अतातारीः अतातारिष्टम् अतातारिष्ट अतातारिषम् अतातारिष्व अतातारिष्म इति इमानि रूपाणि भवन्ति। ततः लृङि अतातरिष्यत् अतातरिष्यताम् अतातरिष्यन् अतातरिष्यः अतातरिष्यतम् अतातरिष्यत अतातरिष्यम् अतातरिष्याव अतातरिष्याम इति इमानि रूपाणि भवन्ति लृङ् लकारे अपि। समीचीनम्। इदानीम् अग्रे ऋगतौ इति कश्चन धातुः वर्तते तद्धातुसम्बद्धानि उदाहरणानि उच्यमानानि सन्ति। तत्र के के विशेषाः भवन्ति इत्यपि उच्यमानम् अधुना वर्तते। तत्र कथिति व्याख्याता अर्तेरति अर्तेरिति मूले अस्ति खलु मूले अस्माभिः यानि रूपाणि तृपलवनसन्तरणयोः दत्तानि सन्ति तानि तु उक्तानि एव खलु। तत्र तातृतादिरता सर्वाणि उक्तानि। इदानीम् अग्रे मूले कथयति अर्तेर्यङ्लुकि पङ्क्तिः पठनीया मूले आदौ अर्तेर्यङ्लुकि द्वित्वे अभ्यासस्य उरदत्वं प्रपरत्वम् अस्तु सः साक्षात् प्रक्रियायामेव प्रविष्टः सा प्रक्रिया अपि वक्ष्यते। कथयति सूचि सूत्रि इत्यादिना ऋधातोर्यङ् तत्र अर्त्यिति धातोः ग्रहणं कृतं खलु। यङ्लुङ्तानि रूपाणि अस्माभिः अत्र उक्तानि सन्ति एव परन्तु अधुना ततः पृथक्
कश्चन विशेषः अत्र वर्तते। तत्र अरार्यते अरार्यते अरार्यन्ते इत्यादीनि रूपाणि भवन्तः स्मरेयुः। अत्र तु कश्चन भेदः कश्चन भेदः अत्र भवति। अस्तु, तस्य लुक् नाम यङोचिच इत्यनेन लुक् भवति। व्यपदेशिवद्भावेन ऋ इत्यस्य आदिभूतात् अचः परत्वात् द्वितीयैकाच्त्वाच्च द्वित्वम्। एवं खलु? अजादेर्द्वितीयस्य इति कथं वा अत्र उपपादयितुं शक्यते इति चेत् व्यपदेशिवद्भावद्वारा अत्र सम्भवति। व्यपदेशिवद्भावश्च कः इति शब्दाधिकारात् आरभ्य अस्माभिः सुष्ठु ज्ञायमानः वर्तते। वयं तद्विषये पठितवन्तः स्मः। आम्, तर्हि का स्थितिः जायते? द्वित्वं जातं खलु, ऋ ऋ इत्येव खलु जायते। अग्रे कथयति अभ्यासऋवर्णस्य अत्वेरपरत्वे अरु ऋ इति स्थिते हलादिशेषेण रेफस्य निवृत्तिः अरु इति स्थिते अभ्यासस्य ऋकु केन ऋतश्च इत्यनेन। सम्यक्। यतोहि व्यपदेशिवद्भावेनैव यमपि ऋकारान्तः वर्तते धातुः। अर ऋ इति जातं खलु। कथयति लटस्तिपि ईडभावे नाम ईटः अभावे उच्यमानमस्ति। अर ऋ ति इति स्थिते तिपि ऋकारस्य गुणे अकारेरपरे सति अरर्तीति रूपमित्यर्थः। मूले अरर्ति इति। परन्तु ततः पूर्वं मूले किम् उक्तम्? आम्, अर्थेर्यङ् लुकि द्वित्वे अभ्यासस्य उरदत्वं प्रवृत्तं ह्रादिशेषः ऋकु। रीगृकोस्तु अभ्यासस्यासवर्णिति इयङ् अरर्ति। अस्तु, तद् वक्ष्यते नाम रीगृकोः परतस्तु वक्ष्यते का व्यवस्था भवति इति। सम्यक्। तत्र एवम् एतावता अरर्ति इति सिद्धं वर्तते। परन्तु अस्तु, अग्रे गमनात् पूर्वम् अत्र ईटः पक्षे अपि रूपं भवेदेव खलु। अरर्ति इति तु ईडभावपक्षे रूपं वर्तते। ईटः पक्षे चेत् अरर्ति इति रुकि सति सिद्धं खलु। अर्ति एवं धातोरपि गुणः जातः खलु। अरर्ति इति जातम्। ईटः पक्षे अग्रे रूपं कथयिष्यति अररीति इति। तद्विषये क्रमशः व्याख्यातः अग्रे कथयिष्यति। अस्तु, तर्हि ऋकः पक्षे इदं रूपं साधितमस्ति खलु। ग्रन्थक्रमानुरोधेन एव गच्छामः। नाम प्रथमपुरुषस्य एकवचने ऋकः पक्षे एषा चर्चा प्रवृत्ता। इदानीं ऋकः पक्षे रीकश्च पक्षे कः विशेषः तत् कथयति। रीरिकोस्त्विति कथयति यङ्लुकि द्वित्वे उरदत्वे हलादिशेषे अरु इति स्थिते रिकि रीकी च कृते एवं खलु। अरु इति अस्ति खलु। अभ्यासस्य खलु भवति ऋगागमः रीगागमश्च। कृते त्रिका स्थितिः जाता अरीऋ कृते कथयति तिपि उत्तरखण्डस्य ऋकारस्य गुणे अकारेरपरत्वे च कृते अरि अर्ति अरी अर्तीति अरि अर्ति अरि इति ऋकः पक्षे खलु। ऋकः पक्षे अरि अर्ति इति एका स्थितिः। अरि अर्ति इति अपरा स्थितिः इति भावः। अत्र मध्ये यदि भवन्तः अर्धविरामं स्थापयन्ति चेत् स्पष्टता भवति। नाम अरि अर्ति इति
एका स्थितिः लभ्यते ऋकः पक्षे, अरि अर्ति इति ऋकः पक्षे स्थितिः लभ्यते इति भावः कथयति। अभ्यासे रेफाद् इवर्णस्य यणं बाधित्वा, इवर्णः नाम अरि अर्ति इत्यत्र रेफात् परतः यः ह्रस्वः इकारः तस्य, अरि अर्ति इत्यत्र रेफात् परतः यः दीर्घः ईकारः तस्य च। रेफात् इवर्णस्य यणं बाधित्वा अभ्यासस्य सवर्णे इति इयङि अरि नाम इयङ् आदेशः भवति, तर्हि अर्य अर्ति, अर्यर्ति, रूपं तुल्यं, यतोहि इकारस्य ऋकः यः ह्रस्वः इकारः तस्य स्थाने अपि इयङ्, ऋकः यः दीर्घः ईकारः तस्य स्थाने अपि इयङ् एव भवति। अतः अर्यर्ति इति ऋगृगोस्तुल्यं रूपम् इत्यर्थः। एवं खलु। इति ईडभावपक्षे तत्र रूपाणि साधितानि। ऋकः पक्षे अरर्ति, ऋकः पक्षे ऋकश्च पक्षे तु एकविधमेव रूपम् अर्यर्ति। यानि ईटः पक्षे का व्यवस्था तत् पश्यामः। कथयति अथ लटस्तिपि ईट् पक्षे आह अररीति, अर्यतीति, अर्यरीति। अत्र ईडागमः मध्ये आगत्य तिष्ठति तावदेव। अतः अर अर इति अररीति इति जायते। एवं खलु। इति ऋकः पक्षे, ऋकः पक्षे अर्यरीति। कथं रूपभेदः, ऋकः ऋकश्च पक्षे रूपभेदः कुतः? भेदः कः नाम इटः पक्षे अपि आदौ ऋगागमपक्षे खलु चिन्तनीयं वा न वा? अतः अररीति इति ऋकः पक्षे वर्तते। एवं खलु। अर्यरीति इति तु ऋकः ऋकश्च पक्षे वर्तते। अत्रापि ऋकि सति ऋकी च सति इयङादेशः समानः एव भवति। अतः रूपे भेदो न भवति इति भावः। समीचीनम्। अन्या प्रक्रिया नाम किञ्चिदेव भेदः अस्ति, अन्या प्रक्रिया तु यथा एकवचने साधिता तद्वदेव अस्ति। अस्तु, इदानीं ऋकः पक्षे द्विवचने अर्त् इति व्याख्याते, अर्त् इति कथयति ऋकि तसि रूपं ङित्वान् न गुणः, अत्र गुणो न भवति इति भावः। ऋकि ऋकि च तत्रापि इयङादेशः भविष्यति। अतः अरि ऋत ऋकारस्य तु गुणः न भविष्यति। तदेव कथयति अग्रे द्वित्वे उरदत्वे हलादिशेषे अऋतस् इति स्थिते ऋकि ऋकि च कृते इयादेशे रूपं नाम रूपं समानं, रूपद्वयमपि अत्र समानमेव भवति, रूपयोः भेदो नास्ति। बहुवचने कथयति इदानीं झि अत् कथयति झि इति अविभक्तिकनिर्देशः उदाहरणसूचनार्थः मूले प्रयुक्तः वर्तते। कथयति अदभ्यस्तात् इति झेः अदादेशः इति यावत् का स्थितिः जायते? अ-ऋ अत् अ-ऋ अत्, यतोहि यङ्लुमन्तः धातुः कः? अ-ऋ इति भवति खलु। अपि च प्रकृते अपि ऋकि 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 च रूपाणि भविष्यन्त्येव खलु। कथयति यणिति, कथयति यणि यणि मूले उक्तवान् खलु यण् भवति इति। तत्र कथयति ऋकि कृते अर् ऋ इति नाम अभ्यासस्य ऋगागमे सति, यतोहि यङ्लुमन्तः धातुः कः अस्ति अत्र? अ-ऋ इति अस्ति। तत्र अभ्यासस्य ऋगागमे सति अ-ऋ अति इति स्थिते
अति नाम अदादेशः भवति झि इत्येतस्य झकारस्य। कथं ऋकारस्य ऋकारस्य यणरेफ इत्यर्थः। का स्थितिः जायते? अर् ऋ अति कथयति। तथा च तदेव स्थितिं कथयति। तथा च अर् ऋ अति इति स्थिते आह रुको रोरिति लोप इति मूले कथयति। रुको रोरि इति लोपः। एवं खलु? का स्थितिः जायते? अर् अति एवं खलु? लक्ष्यमस्ति आरति इति, परन्तु पश्यामः। अपि च रुकः पक्षे इदमस्ति। अग्रे अत्र कश्चन पक्षः पुनः उपस्थाप्यते। किं कथयति? ननु रेफस्य लोपे कर्तव्ये यणादेशसम्पन्नस्य रेफस्य अचः परस्मिन् पूर्वविधौ इति स्थानिकत्वात् ऋकार परकत्वात् रेफपरकत्वाभावात् कथं पूर्वरेफस्य लोपः इत्यतः आह पूर्वत्रासिद्धे तन्निषेधः। मूले कथयति खलु? न च तस्मिन् कर्ते यणः स्थानिवत्वं पूर्वत्रासिद्धे तन्निषेधात्। पूर्वत्रासिद्धीयकार्ये कर्तव्ये स्थानिवत्वनिषेधात् इत्यर्थः। एवं खलु? पूर्वत्रासिद्धं पूर्वत्रासिद्धीये न स्थानिवद्भावः पूर्वत्रासिद्धीये न भवति खलु? एवं खलु? अतः आरति इति कथयति। अरर अति इति स्थिते पूर्वरेफस्य लोपे केन? रोरि इत्यनेन लोपे सति ढ्रलोपे पूर्वस्य दीर्घोण इति दीर्घः। आ ऋ अति आरति इति रूपं भवति। नाम पुनः पुनः अतिशयेन वा गतिं कुर्वन्ति। गत्यर्थकः खलु? तर्हि तु कुटिलतया गतिं कुर्वन्ति इति वा अत्र द्रष्टुं। नित्यं कौटिल्ये गतौ इति पठितं किल पूर्वम् अस्माभिः। कथयति? न च यणः स्थानिवत्वं शङ्क्यं दीर्घविधौ तन्निषेधः इति भावः। नाम अत्र स्थानिवद्भावः यणः न भवति, दीर्घविधौ कर्तव्ये। कुतः? न पदान्तद्विर्वचनपरे लोपस्वरसवर्णानुस्वारदीर्घश्चर्विधिषु इत्युक्तमेव खलु। इति ऋकः पक्षे बहुवचने आरति इति रूपं साधितम्। इदानीं ऋकः रीकश्च पक्षे का व्यवस्था सा उच्यमाना वर्तते। अत्रापि एकविधमेव रूपं भवति। अरिर्यतीति खलु कथयति? द्वित्वे नाम कस्याम् अवस्थायां? ऋ इति धातोः अवस्थायां ऋ उरदत्वे अरुरु हलादिशेषे अरु ऋकि रीकि अरिरु अरीरु इति भावः। ऋकि रीकि च कृते परत्वात् अभ्यासस्य इयङि एवं खलु? अरियरु अरियरु नाम द्वयोः अपि इयङादेशः एव भवति। ततः यणि तत्र यणको भवति बहुवचने खलु? झस्य अदादेशः भवति। अति इत्यपि अस्ति खलु? अरिय ऋ अ अरिय अरिय ऋ अति अरिय ऋ अति कथयति? ऋगृगोस्तुल्यमेव रूपम् इत्यर्थः। तर्हि अरिय ऋ स्थाने रेफः आगच्छति। अरिय ऋ अति अरियृति। अतः एव मूले तथा रूपम् उक्तं वर्तते। अरियृति भवन्तः क्रमशः एतादृशस्थलेषु टिप्पणीपुस्तिकायां लिखन्तः आगच्छन्ति चेत् तत्र स्पष्टता भवति, क्लेशः एव न जायते। सम्यक्। इति प्रथमपुरुषे द्वे रूपे अस्माभिः एकवचने अपि द्विवचने अपि बहुवचने अपि दृष्टे एतावन्ति रूपाणि अत्र भवन्ति। एवं खलु? इदानीम् अग्रे बहुवचनादारभ्य रूपाणि व्याख्यात्र उच्यमानानि सन्ति। यद्यपि मूले तु न सन्ति, व्याख्यात्र उच्यमानानि सन्ति। मूले तु तावत् तत्र आशीर्लिङि एव कश्चन विशेषः उच्यमानः वर्तते। न लिङि एव कश्चन विशेषः उच्यमानः वर्तते। अस्तु, तानपि सर्वान् विशेषान् अपि च इतः प्राक्तनानां लकाराणाम् अपि सर्वाणि रूपाणि वयम् आदाय
अग्रिमपाठे उपस्थिताः भविष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हर्तिवन्तोऽष्टूयमानोऽप्यगुणो विभ्रुविजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तिङन्ते यङ्लुक् प्रकरणस्यास्य अस्माकं क्रमे एषः तत्र अष्टमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।